अष्टलक्ष्मी स्तोत्रम् आदिलक्ष्मी सुमनसवन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनी आदिलक्ष्मी सदा पालय माम् धान्यलक्ष्मी अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मी सदा पालय माम् धैर्यलक्ष्मी जय वरवर्णिनि वैष्णवी भार्गवी मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मी सदा पालय माम् गजलक्ष्मी जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादि समावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् संतानलक्ष्मी अहिखगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि संतानलक्ष्मी त्वं पालय माम् विजयलक्ष्मी जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषित वासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्कर देशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मी सदा पालय माम् विद्यालक्ष्मी प्रणत सुरेश्वरि भारती भार्गवी शोकविनाशिनि रत्नमये मणिमय भूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम् धनलक्ष्मी धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि धुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते
वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् धनलक्ष्मीरूपेण पालय माम्। अष्टलक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीकनकधारास्तोत्रम् वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविसण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषेष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दीर्घहस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्तु ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षः स्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं
भवत्येतन्महाभागे नित्यं तद्वीक्षणान् नृणाम् शरीरारोग्यमैश्वर्यपरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा नः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मां सुहृद्वर्गान् मा पशूनां विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नराः सद्यः सन्त्यक्ता ये त्वया मले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मास्त्याक्षी कदाचन श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृष्णेष्व यत्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धि सम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्ना श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वयं राघवत्वे भवत्सेता रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेखा न पायनी देवत्वे देवदेहेयं मानुषत्वे न मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम् पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसे क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यै वसति न तेषु कदाचिदप्यलक्ष्मीः अष्टलक्ष्मी स्तोत्रम् आदिलक्ष्मी
सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम् धान्यलक्ष्मी अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मी जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम् गजलक्ष्मी जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मी रूपेण पालय माम् संतानलक्ष्मी अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम् विजयलक्ष्मी जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय माम् विद्यालक्ष्मी प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सदा पालय माम् धनलक्ष्मी धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि धुन्दुभिनादसुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनादसुवाद्यनुते
वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् धनलक्ष्मीरूपेण पालय माम्। अष्टलक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीकनकधारास्तोत्रम् वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविसण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषेष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दीर्घहस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्तु ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षः स्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं
भवत्येतन्महाभागे नित्यं तद्वीक्षणान् नृणाम् शरीरारोग्यमैश्वर्यपरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा नः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मां सुहृद्वर्गान् मा पशूनां विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वया मले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मास्त्याक्षी कदाचन श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृष्णेष्व यत्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धि सम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्ना श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वयं राघवत्वे भवत्सेता रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेखा न पायनी देवत्वे देवदेहेयं मानुषत्वे न मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम् पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसे क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यै वसति न तेषु कदाचिदप्यलक्ष्मीः अष्टलक्ष्मी स्तोत्रम् आदिलक्ष्मी
सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम् धान्यलक्ष्मी अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मी जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम् गजलक्ष्मी जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मी रूपेण पालय माम् संतानलक्ष्मी अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम् विजयलक्ष्मी जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय माम् विद्यालक्ष्मी प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सदा पालय माम् धनलक्ष्मी धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि धुन्दुभिनादसुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनादसुवाद्यनुते
वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् धनलक्ष्मीरूपेण पालय माम्। अष्टलक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीकनकधारास्तोत्रम् वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविसण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषेष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दीर्घहस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्तु ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षः स्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं
भवत्येतन्महाभागे नित्यं तद्वीक्षणान् नृणाम् शरीरारोग्यमैश्वर्यपरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा नः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मां सुहृद्वर्गान् मा पशूनां विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वया मले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मास्त्याक्षी कदाचन श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृष्णेष्व यत्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धि सम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्ना श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वयं राघवत्वे भवत्सेता रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेखा न पायनी देवत्वे देवदेहेयं मानुषत्वे न मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम् पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसे क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यै वसति न तेषु कदाचिदप्यलक्ष्मीः अष्टलक्ष्मी स्तोत्रम् आदिलक्ष्मी
सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम् धान्यलक्ष्मी अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मी जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम् गजलक्ष्मी जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मी रूपेण पालय माम् संतानलक्ष्मी अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम् विजयलक्ष्मी जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय माम् विद्यालक्ष्मी प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सदा पालय माम् धनलक्ष्मी धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि धुन्दुभिनादसुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनादसुवाद्यनुते
वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् धनलक्ष्मीरूपेण पालय माम्। अष्टलक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीकनकधारास्तोत्रम्। वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविसण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषेष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दीर्घहस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्तु ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षः स्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं
भवत्येतन्महाभागे नित्यं तद्वीक्षणान् नृणाम् शरीरारोग्यमैश्वर्यपरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा नः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मां सुहृद्वर्गान् मा पशूनां विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वया मले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मास्त्याक्षी कदाचन श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृष्णेष्व यत्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धि सम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्ना श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वयं राघवत्वे भवत्सेता रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेखा न पायनी देवत्वे देवदेहेयं मानुषत्वे न मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम् पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसे क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यै वसति न तेषु कदाचिदप्यलक्ष्मीः अष्टलक्ष्मी स्तोत्रम् आदिलक्ष्मी
सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम् धान्यलक्ष्मी अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मी जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय माम् गजलक्ष्मी जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मी रूपेण पालय माम् संतानलक्ष्मी अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम् विजयलक्ष्मी जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय माम् विद्यालक्ष्मी प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सदा पालय माम् धनलक्ष्मी धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि धुन्दुभिनादसुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनादसुवाद्यनुते
वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् धनलक्ष्मीरूपेण पालय माम्। अष्टलक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीकनकधारास्तोत्रम् वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविसण्डे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषेष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दीर्घहस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्तु ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षः स्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं
भवत्येतन्महाभागे नित्यं तद्वीक्षणान् नृणाम् शरीरारोग्यमैश्वर्यपरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा नः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मां सुहृद्वर्गान् मा पशूनां विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नराः सद्यः सन्त्यक्ता ये त्वया मले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मास्त्याक्षी कदाचन श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृष्णेष्व यत्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धि सम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्ना श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वयं राघवत्वे भवत्सेता रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेखा न पायनी देवत्वे देवदेहेयं मानुषत्वे न मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम् पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसे क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यै वसति न तेषु कदाचिदप्यलक्ष्मीः। श्री विष्णु पुराणे महालक्ष्मी स्तोत्रम संपूर्णम। माता लक्ष्मी की इन स्तुतियों को प्रातःकाल श्रवण करें, माँ लक्ष्मी की कृपा प्राप्त होगी।
घर में धन समृद्धि, सौभाग्य वृद्धि होगी। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ लक्ष्मी।